संस्कृत ईपीजी पाठशालायां भवतां सर्वेषां स्वागतम् अस्ति। अहमस्मि डॉक्टर सुमन कुमार झा। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य साहित्य विभागे सहायकाचार्यपदे कार्यरतोऽस्मि। अद्य संस्कृत ईपीजी पाठशालायां संस्कृत काव्यशास्त्रान्तर्गतं साहित्यशास्त्रे गुणतत्त्वम् इति विषयमधिकृत्य व्याख्यानं करोमि। तत्रापि पाठेऽस्मिन् आनन्दवर्धनाचार्यात् अनन्तरं ये ध्वनिवादिनः आचार्याः सन्ति तेषां ध्वनिवादी आचार्याणां मते गुणतत्त्वस्य किं स्वरूपं, कति च गुणाः, गुणानां के व्यञ्जकवर्णाः सन्ति, अपि च वामनुक्ताः ये 20 गुणाः सन्ति तेषां 20 गुणानां 3 गुणेषु अन्तर्भावः इत्यपि पाठेऽस्मिन् निरूप्यते। इदानीं प्रस्तावना। साहित्यशास्त्रस्य विवेचितत्वेषु गुणतत्त्वम् अति महत्त्वपूर्णं विद्यते। काव्यम् उत्तमं भवेत् एतदर्थम् आवश्यकम् अस्ति यत् तत्र गुणानां संयोगः भवेत्। यद्यपि विविधानि तत्त्वानि काव्येषु भवन्ति परं तेषु तत्त्वेषु गुणतत्त्वमपि विशिष्टम् अस्ति। साहित्यशास्त्रे यद्यपि कालक्रमेण 6 सिद्धान्ताः प्रादुर्भूताः, काव्येषु गुणतत्त्वस्य निरूपणसन्दर्भे प्रायशः भरताद आरभ्य आधुनिककाव्यशास्त्राचार्याणां पर्यन्तं ये काव्यशास्त्रिणः आचार्याः अभवन् ते सर्वे स्वसाहित्यशास्त्रग्रन्थेषु अहमिकया गुणतत्त्वस्य निरूपणं कृतवन्तः, प्रतिपादनं कृतवन्तः। अनेन ज्ञायते यत् काव्येषु गुणतत्त्वस्य स्थितिः अनिवार्या स्थितिः। आनन्दवर्धनेन स्वग्रन्थे धन्यालोके काव्यगुणाः शब्दार्थयोः धर्माः इति निरूपिताः। यद्यपि भरतेन स्वग्रन्थे 10 गुणाः निरूपिताः, दण्डिना अपि 10 गुणाः प्रतिपादिता, परं मध्ये आचार्यभामः स्वग्रन्थे काव्यालङ्कारे 3 एव गुणाः माधुर्योजप्रसादाः निरूपिताः। तत्पश्चात् आचार्यवामनेन स्वग्रन्थे काव्यालङ्कारसूत्रवृत्तौ 20 गुणाः निरूपिताः। तत्र 10 शब्दगुणाः, 10 च अर्थगुणाः आचार्यवामनेन स्वग्रन्थे प्रतिपादिताः। काव्यशास्त्रस्य प्रारम्भादेव काव्यगुणस्वरूपविषये, संख्याविषये, स्थितिविषये, भेदविषये च मतमतान्तराणि दृष्टिपथम् आयान्ति। केचन आचार्याः गुणाः रीत्याश्रिताः इति स्वीकुर्वन्ति, तु केचन आचार्याः रीतिः गुणाश्रिताः इति स्वीकुर्वन्ति। गुणः शब्दार्थयोः धर्मः, रसस्य धर्मो वा इत्यपि विचारणीयः। पाठेऽस्मिन् साहित्यशास्त्रे गुणानां स्वरूपविषये, संख्याविषये च निरूपणं क्रियते। तत्र गुणालङ्कारयोः पार्थक्यम् अपि निरूप्यते। अत्र भरतादारभ्य पंडितराज पर्यन्तं सर्वे काव्यशास्त्राचार्याः स्वसाहित्यशास्त्रग्रन्थेषु गुणतत्त्वस्य विस्तरेण विवेचनं कृतवन्तः। काव्येषु गुणतत्त्वस्य अनिवार्या स्थितिर् इत्यत्रापि आचार्येषु मतैक्यम् अवलोक्यते। अतो अत्र साहित्यशास्त्राचार्याणां गुणविषयकं मतम् ऐतिहासिककालक्रमेण प्रस्तूयते। तत्रापि पाठेऽस्मिन् विशेषतः ध्वनिवादीनाम् आचार्याणां गुणविषयकं चिन्तनं प्रस्तूयते। तत्र आनन्दवर्धन, मम्मट, विश्वनाथ, जगन्नाथ प्रभृत्याचार्याणां मतम् अत्र निरूप्यते। ध्वनिवादीनाम् आचार्याणां गुणनिरूपणं। वामनाचार्यादनन्तरं साहित्यशास्त्रे गुणतत्त्वस्य स्वरूपविषये, संख्याविषये च परिवर्तनं दृश्यते। नवीनैः ध्वनिवादिभिराचार्यैर्गुणानां विवेचनं प्राचीनाचार्याणाम् अपेक्षया भिन्नप्रकारेणैव कृतं। गुणसंख्यादिविषये भामहम् अनुसरन्तः ते त्रीन् गुणान् प्रत्यपादयन्
माधुर्योजः प्रसादान्। आनन्दवर्धनात् पूर्वं भरताचार्येण दशगुणाः प्रतिपादिताः, दण्डिना अपि भरतमनुसृत्य दशगुणाः निरूपिताः। परं वामनाचार्येण स्वग्रन्थे काव्यालङ्कारसूत्रवृत्तौ दशशब्दगुणाः दशचार्थगुणाः आहत्य 20 गुणाः प्रतिपादिताः। यद्यपि गुणानां नामानि पृथक् पृथक् न सन्ति, यानि 10 नामानि शब्दगुणानां सन्ति तान्येव अर्थगुणानामपि वर्तन्ते, परं शब्दार्थयोर्मध्ये गुणविभाजनं सर्वप्रथमं वामनेन समुपस्थापितम्। एवं स्वरूप विषयेपि अलङ्कारवादिभिः अलङ्कारान्तर्गते गुणाः स्थाप्यन्ते। दण्डिना उक्तं यत् सर्वे पदार्थाः अलङ्कारवाचकाः सन्ति यदि ते काव्यशोभां वर्धयन्ति, काव्यशोभां सम्पादयन्ति, तत्र गुणरसादयो अन्तर्भूताः भवन्ति। रीतिवादिना वामनेन गुणस्य प्रतिष्ठा वर्धिता। तेनोक्तं रीतिरात्मा काव्यस्य विशिष्टा पदरचना रीतिः विशेषो गुणात्मा। अनेन गुणाः काव्यात्मस्थानीयाः इति निर्धारितः। वामनमते गुणाः काव्यशोभायाः कर्तारः सन्ति। गुणाः नित्याः सन्ति, अलङ्काराश्च अनित्यधर्माः सन्ति। यथा काव्यशोभायाः कर्तारो धर्मा गुणाः तदतिशय हेतवस्तु अलङ्काराः। इत्थमस्माभिर्दृश्यते यद्ध्वनिकारात् पूर्वं गुणस्य स्थितिः कीदृशी आसीत्, परं ध्वन्यालोककारस्य आनन्दवर्धनस्य अनन्तरं साहित्यशास्त्रे गुणविषयकं चिन्तनं सर्वथा परिवर्तितम्। यद्यपि ध्वनिवादिनो गुणसंख्या विषये भामहमतम् अनुसृतवन्तः, परं गुणस्वरूप विषये ते अलङ्कारवादिनां मतं सर्वथा निराकृत्य स्वमतं स्थापितवन्तः। इदानीम् आनन्दवर्धनमते गुणस्वरूपं। ध्वनिसिद्धान्तस्य प्रतिपादकः आनन्दवर्धनो ध्वन्यालोकस्य द्वितीये उद्योते गुणस्वरूपं गुणसंख्यां गुणालङ्कारयोश्च पार्थक्यं प्रतिपादितवान्। यथा तेनोक्तं तमर्थम् अवलम्बन्ते ये अंगिनं ते गुणाः स्मृताः अंगाश्रितास्तु अलङ्काराः मन्तव्याः कटकादिवत्। वृत्तौ तेन स्पष्टीकृतं ये तमर्थं प्रतीयमानमर्थं रसादिलक्षणम् अंगिनं सन्तम् अवलम्बन्ते ते गुणाः शौर्यादिवत् भवन्ति। वाच्यवाचकलक्षणान्यङ्गानि ये पुनः तदाश्रिताः ते अलङ्काराः मन्तव्याः कटकादिवत्। ध्वनिसिद्धान्तं प्रतिपाद्य आनन्दवर्धनो गुणानां नियतं रसधर्मत्वं संस्थाप्य प्रदर्श्य च अलङ्काराः काव्यशरीरं शब्दार्थयुगलम् आश्रयन्ते। इत्थं ध्वनिकारमते गुणाः रसधर्माः सन्ति, अलङ्काराः शब्दार्थयोः धर्माः सन्ति। अनेन तेन गुणालङ्कारयोः पार्थक्यमपि सर्वप्रथमं प्रतिपादितम्। यथा शूरता वीरता दया दाक्षिण्यादयो गुणाः शरीरान्तरभूते आत्मनि विद्यमानाः तम् उत्कर्षयन्ति, तथैव माधुर्योजः प्रसादाः प्राधान्येन अंगीभूते रसे विद्यमानाः रसस्येवोत्कर्षं वर्धयन्ति। आनन्दवर्धनेन स्वपूर्ववर्ती आचार्याणां गुणस्वरूप विषयकं गुणसंख्या विषयकं च मतं न स्वीकृतम्, अपितु सर्वेभ्यो भिन्नं विलक्षणं वे मतम् अंगीकृतं। गुणानां रसधर्मत्वं सर्वप्राथम्येन आनन्दवर्धनेन स्वीकृतं। ततः पूर्वं गुणाः शब्दार्थयोः धर्माः आसन्। इदानीम् आनन्दवर्धनमते माधुर्यगुणाः। माधुर्यलक्षणं व्याहरणशृङ्गारेव सर्वेषां रसानाम् अपेक्षया अत्यधिकाह्लादजनकत्वान् मधुर इति उच्यते। शृङ्गारान्वितं रसमयं काव्यम् आश्रित्य माधुर्यगुणः तिष्ठति। यथा च उक्तं तेन शृङ्गारेव मधुरः परः प्रह्लादनो रसः तन्मयं काव्यम् आश्रित्य माधुर्यं प्रतितिष्ठति। शृङ्गार एव रसान्तरापेक्षया मधुरः प्रह्लादहेतुत्वात् तत्प्रकाशन परशब्दार्थतया काव्यस्य स माधुर्यलक्षणो गुणः। अस्य गुणस्य स्थितिः विप्रलम्बशृङ्गारे करुणरसे च उत्तरोत्तरम् आधिक्ये भवति। कारणम् एतदेव विद्यते यत् क्रमेण विप्रलम्बशृङ्गारे करुणे च मनो अधिकम् आर्द्रतां प्राप्नोति। यथा शृङ्गारे विप्रलम्भाख्ये करुणे च प्रकर्षवत् माधुर्यम् आर्द्रतां याति यतस्तत्राधिकं मनः। आनन्दवर्धनमते ओजो गुणः। ध्वनिकारानुसारेण काव्ये विद्यमाना रौद्रादयो रसा दीप्त्या ज्ञायन्ते। ताम दीप्तिम् अभिव्यक्तये शब्दार्थो निमित्तभूतो स्तः। शब्दार्थावाश्रित्य ओजो गुणो व्यवस्थितो भवति। यथा रौद्रादयो रसा दीप्त्या लक्ष्यन्ते काव्यवर्तिनः तद् व्यक्तिहेतु शब्दार्थावाश्रित्य ओजो व्यवस्थितम्।
रुद्रादयो हि रसाः पराम दीप्तिम् उज्ज्वलतां जनयन्ति इति लक्षणया ते एव दीप्तिरिति उच्यते। तत्प्रकाशनपरः शब्दो दीर्घसमासरचनालङ्कृतं वाक्यं। रुद्रादयो रसाः दीप्तिम् उत्पादयन्ति ते एव कारणानि भवन्ति। तेभ्यः समुत्पन्नम् आस्वादस्वरूपं कार्यमेव दीप्त्यापरनामनि विशिष्टप्रकारा चित्तवृत्तिर्भवति। दीप्तिस्वरूपचित्तवृत्तया रुद्रादयो रसा अन्यरसेभ्यः पृथग्भूता प्रतीयन्ते। अतो रुद्रादयो रसाः कारणानि भवन्ति, तेषां कार्यम् ओजे भवति। रुद्रादिपदेन अत्र वीरादभूतरसयोरपि ग्रहणं भवति। दीर्घसमासेर्घटिता रचना ओजो गुणं व्यनक्ति। यथा युगुयः शस्त्रं बिभर्ति गुरुमदः पाण्डवीनां चमूनां यो यः पाञ्चालगोत्रेषु सुरधिकवया गर्भशय्यां गतो वा यो यस्तत्कर्म साक्षी चरति मयि रणे यश्च प्रतीपः क्रोधान्धः तस्य स्वयमपि जगतामन्तकस्यान्तकोऽहम्। अत्र उदाहरणे दीर्घसमासरचना वर्तते, परम अत्र अर्था ओजोगुणव्यञ्जको अस्ति। इत्थं शब्दार्थो आश्रित्य ओजोगुणो व्यवस्थितो भवति। आनन्दवर्धनमते प्रसादगुणः। आनन्दवर्धनमते काव्यस्य सर्वेषु रसेषु सामान्यतया यत् समर्पकत्वं स एव प्रसादगुणेनाभिधीयते। शब्दार्थयोः स्वच्छता विमलता प्रसादगुणोपेता भवति। अयं गुणो माधुर्योजवत् कश्चिद् रसस्य शब्दस्य अर्थस्य च अपेक्षां विनैव सर्वेषु रसेषु समग्रासु रचनासु च साधारणतया तिष्ठति। प्राधान्येन व्यङ्ग्यरसादीनामपेक्षयैव व्यवस्थितो अवगन्तव्यः। यथा समर्पकत्वं काव्यस्य यत्तु सर्वरसान् प्रति सप्रसादो गुणो ज्ञेयः सर्वसाधारणक्रियः। प्रसादस्तु स्वच्छता शब्दार्थयोः, स च सर्वरससाधारणो गुणः। सर्वरचनासाधारणश्च व्यङ्ग्यार्थापेक्षयैव मुख्यतया व्यवस्थितो मन्तव्यः। यथा शुष्ककाष्ठे अनतिचिरेण अग्निप्रवेशो भवति अथवा प्रक्षालिते वस्त्रे जलं सद्यः एव व्याप्तं भवति, तथैव प्रसादगुणयुक्तं काव्यं सहृदयं व्याप्य स्वात्मानं प्रत्याकर्षयति। सादृश्यसम्बन्धेन लक्षणयोपचारेण वा या झटिति व्यङ्ग्यार्थस्य प्रत्यायिका शब्दार्थयोः विशेषता सा प्रसादगुणेन व्यवह्रियते। आनन्दवर्धनदृशा प्रसादगुणस्य काव्ये सर्वत्र साम्राज्यं भवति। इत्थम् आनन्दवर्धनेन गुणनिरूपणे या सरणिः प्रतिपादिता तामेव सरणिम् अवलम्ब्य परवर्तिभिः ध्वनिवादिभिराचार्यैः साहित्यशास्त्रे गुणतत्त्वस्य विवेचनं कृतं। तत्र मम्मट विश्वनाथ जगन्नाथ प्रभृतीनाम् आचार्याणां गुणविवेचनं विशिष्टं विद्यते। तत्र मम्मटेन काव्यप्रकाशे विश्वनाथेन साहित्यदर्पणे गुणतत्त्वसन्दर्भे सर्वेषामेव मतानां सारगर्भिता समीक्षा विहिता अस्ति। तत्र द्वयोः ग्रन्थयोः गुणविवेचनप्रसङ्गे षड्विषयाः प्रतिपादिताः सन्ति। ते यथा गुणलक्षणं काव्ये च तेषां स्थानं, गुणालङ्कारयोर्भेदः, गुणानां संख्या, वामनोक्तविंशतिः गुणानां त्रिषु गुणेषु अन्तर्भावः, गुणस्वरूपं, गुणानां च रसविशेषैः सह सम्बन्धः, गुणानां व्यञ्जनहेतवः। अत्र क्रमशः एतेषां विषयाणां निरूपणं क्रियते। मम्मट कृतं गुणलक्षणम्। आचार्य मम्मटेन स्वग्रन्थे काव्यप्रकाशे गुणस्वरूपम् इत्थं प्रतिपादितं। यथा ये रसस्याङ्गिनो धर्माः शौर्यादयैवात्मनः उत्कर्षहेतवस्ते स्युः अचलस्थितयो गुणाः। अर्थात् काव्ये रसाः अङ्गीरूपेण भवन्ति, गुणाश्च तेषां नियद्धर्माः सन्तो हि उपकारकाः विद्यन्ते। काव्ये अङ्गीभूतेषु रसेषु गुणाः तथैव निवसन्ति यथा शरीरे अङ्गीभूते हि आत्मनि शौर्यादयो गुणाः निवसन्ति। वृत्तौ तेनोक्तम् आत्मनः एव हि यथा शौर्यादयो न आकारस्य तथा रसस्येव माधुर्यादयो गुणा न वर्णानाम्। अतएव माधुर्यादयो रसधर्माः समुचितैर्वर्णैर्व्यज्यन्ते न तु वर्णमात्राश्रयः। अनेन एतत् प्रतीयते यत् गुणानां रसेन सह नियतसम्बन्धो अस्ति। गुणाः रसं विना न तिष्ठन्ति, स्थितश्च अवश्यं रसस्योत्कर्षं कुर्वन्ति इति। यद्यपि मम्मटेन मुख्यरूपेण गुणानां रसधर्मत्वम् अभिहितं, परं काव्यलक्षणे
गुणानां शब्दार्थधर्मत्वमपि कथितं यथा तददोषो शब्दार्थो सगुणावनलंकृति पुनः क्वापि। विश्वनाथकृतं गुणलक्षणं रसवादिना विश्वनाथेनापि काव्ये गुणानाम् एतदेव लक्षणं स्थानं च स्वीकृतं यथा रसस्यांगित्वमाप्तस्य धर्माः शौर्यादयो यथा गुणाः माधुर्यम् ओजो अथ प्रसाद इति ते त्रिधा। वृत्तौ तेनोक्तं यथा खलु अंगित्वमाप्तस्यात्मनः उत्कर्षहेतुत्वात् शौर्यादयो गुणशब्दवाच्याः तथा काव्ये अंगित्वमाप्तस्य धर्माः स्वरूपविशेषा माधुर्यादयोऽपि स्वसमर्पकपदसन्दर्भस्य काव्य व्यपदेशस्योपैकानुगुण्यभाजः इत्यर्थः। इत्थं विश्वनाथाचार्यमतेऽपि गुणानां रसमात्रस्य सिद्धमेव। पंडितराज जगन्नाथोऽपि गुणनिरूपणे एतदेवाभिमतम् अंगीकृतवान्। गुणालङ्कारयोर्भेदः गुणानां लक्षणं स्थानं च निर्धार्य ध्वनिवादिभिराचार्यैरलङ्काराणामपि स्वरूपं प्रतिपादितम्। इदानीं गुणालङ्कारयोः पार्थक्यसन्दर्भे मम्मटाचार्यस्याभिमतम्। गुणालङ्कारयोः पार्थक्यसन्दर्भे मम्मटेन प्रोक्तम् उपमादयो अलङ्काराः काव्ये विद्यमानं रसं वाच्यवाचक रूपाङ्गद्वारेण कदाचित् तथैव उपकुर्वन्ति यथा हारादयो अलङ्काराः शरीरशोभां वर्धयित्वा तदुपकुर्वन्ति। यथा च उक्तं तेन उपकुर्वन्ति तं शन्तं ये अङ्गद्वारेण जातुचित् हारादिवदलङ्कारास्तेनुप्रासुपमादयः। इत्थं गुणालङ्कारस्वरूप विवेचनेन तत् स्थान निर्धारणेन च तयोः परस्पर भेदोऽपि सुस्पष्टो भवति। तयोर्भेदः एवं वर्ण्यते। गुणाः काव्यस्य आत्मभूतस्य रसस्य धर्माः रसञ्च उपकुर्वन्ति परम अलङ्काराः काव्यशरीरभूतौ शब्दार्थौ एव उपकुर्वन्ति। गुणाः रसं साक्षाद्रूपेण उपकुर्वन्ति परम अलङ्काराः शब्दार्थद्वारेण रसम् उपकुर्वन्ति। गुणानां रसैः सह स्थितिः अविनाभाव संबंधेन भवति। रसेषु विद्यमानेषु गुणाः तत्र नियतरूपेण तिष्ठन्ति। रसेषु अविद्यमानेषु गुणाः अपि नावतिष्ठन्ते। ते रसानां नियतधर्माः परमलङ्काराणां नैषा स्थितिः। रसेषु अविद्यमानेषु जातुचिदलङ्काराः भवन्ति न वा भवन्ति। अलङ्कारेषु स्थितेषु रसाः भवन्ति न वा भवन्ति। विद्यमानं रसं गुणाः नियतम् उपकुर्वन्ति परम अलङ्काराः सन्तं रसं जातुचित् उपकुर्वन्ति न वा उपकुर्वन्ति। गुणालङ्कारभेद प्रदर्शनावसरे मम्मटाचार्येण प्राचीनाचार्याणां मतान्यपि समीक्षितानि। भामह कृतकाव्यालङ्कारस्य टीकाकारः उद्भटो भामह विवरणे गुणालङ्कारयोरभेदं प्रतिपादितवान्। तेन प्रोक्तं काव्यगतगुणालङ्कारयोः न कोऽपि भेदः। लौकिकेषु शौर्यादिगुणेषु कटकाद्यलङ्कारेषु च विभेदो अस्त्येव। यतः शौर्यादिगुणानाम् आत्मना सह समवायसम्बन्धः कुण्डलाद्यलङ्काराणां च शरीरेण सह संयोगसम्बन्धः वर्तते। परन्तु काव्ये हि ओजः प्रभृतयो गुणाः अनुप्रासुपमादयश्च अलङ्काराः सर्वे अपि समवायसम्बन्धेन एव तिष्ठन्ति। अतः काव्यगतगुणालङ्कारयोः न कोऽपि विभेदः कर्तुं शक्यते इति उद्भटाचार्यस्य मतम्। गुणालङ्कारयोः भेदकरणं परम्परा प्राप्तमेव। अतो गड्डलिका प्रवाहेनैव येषां भेदः समीक्षकैः परिकल्प्यते इति उक्तम् उद्भटाचार्येण। उद्भटाचार्यस्य मतं नाङ्गीकृतं मम्मटाचार्येण अपितु तन्मतं खण्डितं मम्मटाचार्येण। पूर्वं तु स्वग्रन्थे काव्यप्रकाशे उद्भटाचार्यस्य मतं प्रतिपादितम् अनन्तरं तस्य मतस्य निराकरणमपि कृतं। यथा एवं च समवायवृत्त्या शौर्यादयः संयोगवृत्त्या तु हारादयः इति अस्तु गुणालङ्काराणां भेदः। ओजः प्रभृतीनाम् अनुप्रासुपमादीनां च उभयेषामपि समवायवृत्त्या स्थितिर् इति गड्डलिका प्रवाहेनैव येषां भेदः इति यत् उक्तम् उद्भटाचार्येण तन्नाङ्गीकृतं मम्मटाचार्येण। तेन उक्तम् इत्यभिधानम् असत्। तन्मते तु गुणानां रसनिष्ठधर्मत्वात् अलङ्काराणां च शब्दार्थनिष्ठधर्मत्वात् गुणालङ्कारयोः भेदो अङ्गीकरणीय एव। अतएवोक्तं तेन एष एव च गुणालङ्कारप्रविभागः। वामनोक्तं गुणालङ्कारभेदम् अपि मम्मटो नाङ्गीकृतवान्। काव्ये गुणाः
रसनिष्ठधर्माः सन्ति अलङ्काराश्च शब्दार्थनिष्ठा ये भवन्ति यद्यपि गुणाः उपचारेण शब्दार्थनिष्ठाः अपि भवन्ति। विश्वनाथस्याभिमतं सन्दर्भेऽस्मिन् विश्वनाथाचार्यस्य मतमपि अवलोकनीयं वर्तते। यथा च उक्तं तेन शब्दार्थयोरस्थिराय धर्माः शोभातिशायिनः रसादीन् उपकुर्वन्तो अलङ्काराः ते अङ्गदादिवत्। वृत्तौ तेन स्पष्टीकृतं यथा अङ्गदादयः शरीरशोभातिशायिनः शरीरिनम् उपकुर्वन्ति तथानुप्रासुपमादयः शब्दार्थशोभातिशायिनो रसादेरुपकारकाः। अलङ्काराः अस्थिरा इति नैषां गुणवद् आवश्यकी स्थितिः काव्येषु। इत्थं विश्वनाथाचार्यमते अपि काव्येषु गुणाः रसस्य स्थिरधर्माः सन्ति अलङ्काराः शब्दार्थयोः अस्थिराः धर्माः सन्ति। अलङ्काराः शब्दार्थशोभां संवर्धयन् रसादेरुपकारकाः भवन्ति। इत्थं मम्मटाचार्यस्य मतं विश्वनाथेनापि स्वीकृतम्। इदानीं गुणानां संख्या। प्राचीनैराचार्यैः गुणसंख्या विषये विभिन्नानि मतानि प्रदर्शितानि। यथा भरतेन 10 गुणाः प्रतिपादिताः, भामहेन 3 गुणाः प्रतिपादिताः, दण्डिना 10 गुणाः प्रतिपादिताः, अग्निपुराणकारेण 29 गुणाः स्वीकृता, वामनेन 20 गुणाः प्रतिपादिताः, कुन्तकेन 6 गुणाः, भोजराजेन 24 गुणाः प्रोक्ताः। एतासु विमतिषु ध्वनिवादिनः आचार्याः गुणानां संख्यां नियम्य 3 एव प्रतिपादितवन्तः। ते वर्तन्ते माधुर्योजः प्रसादाः। उत्तरवर्तिभिः काव्यशास्त्रकृतभिः ध्वनिवादीनाम् आचार्याणाम् एव मतं समर्थितं। गुणाः 3 एव भवन्ति। यथा चोक्तं मम्मटेन माधुर्योजः प्रसादाख्यः 3 न पुनर्दश। विश्वनाथजगन्नाथाभ्यामपि 3 एव गुणाः स्वीकृता। इदानीं गुणस्वरूपं गुणानां च रसविशेषैः सह सम्बन्धः। गुणानां लक्षणस्य संख्यायाः निर्णये संजाते प्रतिगुणस्वरूपं वर्णनीयं विद्यते। अथ च रसविशेषेण सह गुणानां सम्बन्धो अपि अवगन्तव्यः। अत्र ध्वनिवादिभिरङ्गीकृतानां 3 गुणानां स्वरूपं यथाक्रमं प्रस्तूयते। माधुर्यगुणः आह्लादरूपं माधुर्यं द्रुतिकारणं भवति। सहृदयद्रविभवनम् एव द्रुतिः। माधुर्यगुणः संभोगशृङ्गारे करुणे विप्रलम्बशृङ्गारे शान्ते चावतिष्ठते। क्रमशश्च उत्तरोत्तरम् अतिशयेन वर्धते। सहृदयमनांसि तत्र सर्वाधिकं रमन्ते। यथा चोक्तं मम्मटाचार्येण आह्लादकत्वं माधुर्यं शृङ्गारे धृतिकारणं करुणे विप्रलम्भे तत् शान्ते चातिशयान्वितम्। अत्र धृतिः गलितत्वम् इव। सन्दर्भेऽस्मिन् विश्वनाथाचार्यस्य मतं किञ्चित् भिन्नं वर्तते। यथा चित्तद्रवीभावमयो आह्लादो माधुर्यम् उच्यते संभोगे करुणे विप्रलम्भे शान्ते अधिकं क्रमात्। इत्थं मम्मटमते चित्तद्रवीभावस्य कारणं शृङ्गारे स्थीयमानं यद् आह्लादस्वरूपं स माधुर्यगुणः उच्यते। संभोगशृङ्गारे चित्तस्य धृतिर्भवति। धृतिरेका विशिष्टा प्रक्रिया वर्तते यस्यां काठिन्य मन्यु क्रोधाद्युपहित विक्षेप परित्यागेन द्वेषादिजन्य काठिन्याभावात् चेतसः विगलितत्वमिव सहृदय चित्ताद्रप्रायता जायते। तया सामाजिका एकाग्रमनसा आह्लादस्वरूपम् आनन्दम् अनुभवन्ति। शृङ्गारादयो रसाः आनन्दस्वरूपाः सन्ति। येषु सहृदयानां चित्तं द्रवति स एव धर्मविशेषेण विद्यमाने माधुर्येनाभिधीयमाने रसे उत्तरोत्तरोत्कर्षेण विराजते। न केवलं माधुर्यगुणः संभोगशृङ्गारे तिष्ठति अपितु करुणविप्रलम्बशान्तरसेष्वपि उत्तरोत्तराधिक्येन माधुर्यगुणः विलसति। इदानीं माधुर्यगुणस्य व्यञ्जकवर्णः। मम्मटेनोपचारेण माधुर्यादिगुणानां शब्दगुणत्वं प्रत्युपादि गुणानां व्यञ्जकत्वं वर्णसमासरचनायाः आधारेण निरूपितं। यद्यपि संघटनादयो विशिष्टगुणाभिव्यञ्जनहेतवो भवन्ति इति नियमः, तथापि नियमोऽयं नैकान्तिकः। वक्तृवाच्यप्रबन्धानाम् औचित्येनपेक्षया च अन्येनैव प्रकारेण तेषां प्रयोगो विधीयते। यथा वक्तृवाच्यप्रबन्धानाम् औचित्येन क्वचित् क्वचित् रचनावृत्तिवर्णानाम् अन्यथात्वमपि इष्यते। ट ठ ड ढ वर्णरहिताः कादयो मान्ताः कवर्ग चवर्ग तवर्ग पवर्गाः सर्वे वर्णाः ह्रस्व व्यवहितो रेफणकारो स्पर्शवर्णाः य र ल वर्णाः अल्पसमासा समासरहिता वा मधुररचनाः माधुर्यगुणाभिव्यञ्जकाः भवन्ति। यथा मूर्धनी वर्गान्तकाः स्पर्श अटवर्गारणौ लघु
अवृत्तिर्मध्यवृत्तिर्वा माधुर्ये घटना तथा। विश्वनाथेनापि उक्तं मूर्धनि वर्गान्त्यवर्णेन युक्ताष्टाठान विना रणौ लघु च तद व्यक्तो वर्णाः कातरता तथा अवृत्तिरल्पवृत्तिर्वा मधुरा रचना तथा। माधुर्य गुणस्य उदाहरणं यथा लता कुंजं गुंजन मदवदलिपुंजं च पलयन समालिंगन नंगम दुत्तरमनंगम प्रवलयन मरुणमंदम मंदम दलितमरविंदम तरलयन रजो बृंदम विंदन किरतिमकरंदम दिशि दिशि। अत्र माधुर्यगुणाभिव्यञ्जकाः वर्णाः विद्यन्ते। इदानीम् ओजोगुणः। ओजोगुणः दीप्तिं परमामुज्ज्वलतां समुद्भावयति। अस्य स्वरूपं विद्यते चित्तस्य अतिविस्तृतेः। वीरे विभत्से रौद्रे च रसे गुणोऽयम् अवतिष्ठते। क्रमशश्च उत्तरोत्तरम् अस्य अतिशयो भवति। ओजगुणस्वरूपसन्दर्भे मम्मटेनोक्तं दीप्त्यात्मविस्तृतेर्हेतुर् ओजो वीररस स्थितिः। विभत्स रौद्ररसयोः तस्याधिक्यं क्रमेण च। साहित्यदर्पणकारेणापि उक्तम् ओजः चित्तस्य विस्ताररूपं दीप्तत्वम् उच्यते वीरविभत्स रौद्रेषु क्रमेणाधिक्यम् अस्य तु। चित्तस्य विस्ताररूपदीप्तत्व जनक ओजो गुणो चित्तस्य विस्ताररूपदीप्तत्व जनकः ओजो गुणो वर्तते। दीप्तिरेका विशिष्टा वृत्तिः यया मनः प्रज्वलितमेव जायते। इतदेव चित्तस्य विस्तारः इति उच्यते। भिन्न विषयत्वेन अथवा प्रतिकूल विषयत्वेन दीप्तिः द्रुतेः विरोधिनी वर्तते। अस्य गुणस्य वीररसे अवस्थितिः प्रतिपादिता। न केवलं वीररसे ओजो गुणः तिष्ठति अपितु वीररसवत् विभत्सरसे रुद्ररसे चापि अस्यावस्थितिः। वीररसात् विभत्से विभत्सापेक्षया रुद्ररसे आधिक्येन चित्तस्य दीप्तिर्भवति। अतएव क्रमेण वीरविभत्स रुद्ररसेषु ओजो गुणः उत्कर्षरूपेण विराजते। इदानीम् ओजो गुणस्य व्यञ्जकः वर्णाः। ओजो गुणस्याहि व्यञ्जकवर्णाः इत्थं निरूपिताः। वर्गाणां प्रथम तृतीय वर्णानां द्वितीय वर्णैः सह संयोगः। तुल्यवर्णानां परस्परं संयोगः। टवर्गस्य आद्यः चत्वारो वर्णाः ट ठ ड ढ वर्णाः श ष वर्णौ वर्णानां रेफेन सह संयोगः। दीर्घसमासा उद्धता उत्कटा च रचना ओजो गुणाभिव्यञ्जकाः भवन्ति। यथा चोक्तं मम्मटेन योग आद्य तृतीयाभ्याम् अन्त्योः रेफ तुल्ययोः तादिः शशौ वृत्तिदैर्घ्यं गुम्फ उद्धत ओजसि। वृत्तौ तेन स्पष्टीकृतं वर्ग प्रथम तृतीयाभ्याम् अन्त्योः द्वितीयचतुर्थयोः रेफेण अध उपरि उभयत्र वा यस्य कश्चित् तुल्ययोः तेन तस्यैव सम्बन्धः। टवर्गो अर्थात् णकारवर्जः। षकार षकारो दीर्घसमासः विकटा संघटना ओजसः। साहित्यदर्पणकारेणापि एवमेव प्रतिपादितम् अस्ति। ओजो गुणस्य उदाहरणं यथा चञ्चदभुज भ्रमित चण्डगदाभिघात संचूर्णितोरुयुगलस्य सुयोधनस्य स्त्यानावनद्ध घणशोणितशोणपाणि ऋतं शैष्यति कचांस्तव देवी भीमः। पद्येष्मिन् तादृशाः व्यञ्जकवर्णाः विद्यन्ते। अतः पद्यमिदम् ओजगुणस्य उदाहरणम्। इदानीं प्रसादगुणस्वरूपं। प्रसादगुणस्वरूपं ध्वनिवादिभिराचार्यैरित्थं प्रस्तूयते। यथा चोक्तं मम्मटेन शुष्केन्दनागनिवत् स्वच्छजलवत् सहसैव यः व्यापनोति अन्यत् प्रसादो वसौ सर्वत्र विहितस्थितिः। वृत्तौ तेन स्पष्टीकृतम् अन्यद् इति व्याप्यं यः चित्तं सर्वत्रेति सर्वेषु रसेषु सर्वासु रचनासु च। विश्वनाथाचार्येणापि साहित्यदर्पणे तदैव प्रोक्तं चित्तं व्यापनोति यः क्षिप्रं शुष्केन्धनमिवानलः स प्रसादः समस्तेषु रसेषु रचनासु च। अर्थात् अग्निः यथा शुष्ककाष्ठे झटिति प्रसरति जलं यथा स्वच्छवस्त्रं सहसा व्यापनोति तथैव प्रसादः झटिति चित्तम् अभिव्याप्य आधाराधे संबंधेन सर्वेषु रसेषु सर्वासु रचनासु च व्यञ्जक संबंधेन तिष्ठति इति। प्रसादगुणः चित्तस्य विकास हेतुर्वर्तते। प्रसाद सद्भावे सर्वे रसः चित्तं व्याप्नुवन्ति। तत्र वीररुद्रादिरसेषु प्रसादाख्यो गुणः शुष्केन्धनाग्निवत् चित्तं व्याप्नोति। पुनः श्रृंगारकरुणादिषु स्वच्छवस्त्रे जलवत् प्रसादगुणः सहसा व्याप्नोति। अस्य गुणस्य सर्वत्र स्थितिः प्रदर्शिता। अनेन ज्ञायते यद् अत्र द्रुति दीप्ति विकासरूपाः तिस्रो अवस्थाः निवसन्ति। मम्मट विश्वनाथयोः प्रसादगुणलक्षणम् आनन्दवर्धनमतम् अनुसरति। ध्वनिकारः कथितवान् यत्
काव्यस्य सर्वान् रसान् प्रति यो समर्पकत्व गुणः स एव प्रसाद गुणेन आविधीयते। प्रसाद गुणस्याभिव्यञ्जकाः वर्णाः येषां वर्णानां समासानां पदानां रचनानां च श्रवणमात्रेण अर्थप्रतीतिर्भवति श्रवणसमनन्तरमेवार्थज्ञानं जायते ते सर्वे प्रसादगुणाभिव्यञ्जकाः भवन्ति। यथा च उक्तं मम्मट विश्वनाथाभ्यां श्रुतिमात्रेण यस्मात्तु येन अर्थप्रत्ययो भवेत् साधारणः समग्राणां सप्रसादो गुणो मतः शब्दाः तद्व्यञ्जकाः अर्थबोधकाः श्रुतिमात्रतः समग्राणाम् इत्युक्ते रसानां संघटनानां च। इदानीं प्रसादगुणस्य उदाहरणं यथा परिम्लानं पीनस्तन जघनसङ्गादुभयतः तनोर्मध्यस्यान्तः परिमिलनमप्राप्य हरितम् इदं व्यस्तन्यासं श्लथभुजलताक्षेपवलनैः कृशाङ्ग्याः सन्तापं वदति विशिनीपत्रशयनं। पद्येऽस्मिन् सरलानि पदानि वर्तन्ते यानि पदानि प्रसादगुणम् अभिव्यञ्जयन्ति। इदानीं वामनोक्तगुणानां त्रिषु गुणेषु अन्तर्भावः। ध्वनिकारात् पूर्वं साहित्यशास्त्रे गुणसंख्यास्वरूपविषये च वामनाचार्यस्याभिमतं समादृतम् आसीत्। वामनेन 10 शब्दगुणाः 10 च अर्थगुणाः इत्थं 20 संख्याकाः गुणाः प्रोक्ताः। ध्वनिवादिभिः मम्मट विश्वनाथ प्रभृतिभिः न केवलं 3 एव गुणाः स्वीकृताः अपितु वामनोक्तानां 10 शब्दगुणानाम् अन्तर्भावः माधुर्योजः प्रसादेषु 3 एव गुणेषु कृतः। 10 च ये अर्थगुणाः प्रतिपादिताः वामनेन ते अर्थगुणाः ध्वनिवादिभिः गुणाः एव न सन्ति इति प्रतिपादिताः। वामनोक्तान् 10 शब्दगुणान् विश्लेषयिता मम्मटेन प्रोक्तं। वामनोक्तानां केषाञ्चन गुणानाम् अन्तर्भावः 3 एतेषु गुणेषु भवति। केचन दोषाभावरूपाः सन्ति केचन च दोषरूपाः लक्ष्यन्ते। यथा च उक्तं तेन माधुर्योजः प्रसादाख्यः 3 पुनर्दशः। तत्र केचिद् अन्तर्भवन्त्येषु दोषत्यागात् परे श्रिताः अन्ये भजन्ति दोषत्वं कुत्रचित् न ततो 10। इदानीं वामनोक्तानां 10 शब्दगुणानां 10 अर्थगुणानां समीक्षा निम्न प्रकारेण अत्र प्रस्तूयते। या समीक्षा मम्मटेन स्वग्रन्थे काव्यप्रकाशे विश्वनाथेन च साहित्यदर्पणे प्रतिपादिता अस्ति। येन माधुर्योजः प्रसादानामेव 3 गुणानाम् अस्तित्वं सिद्धयति। यथा वामनोक्ताः शब्दगुणाः 10 सन्ति। तत्र यः प्रथमः श्लेषः स तु ओजो गुणे एव अन्तर्भवति। समाधिः ओजो गुणे एव अन्तर्भवति। उदारता ओजसी एव अन्तर्भवति। प्रसादः ओजसी एव। ओजः ओजो गुणे एव। माधुर्यं माधुर्यगुणे अन्तर्भावः। अर्थव्यक्तिः प्रसादगुणे एव अन्तर्भावः। समता क्वचित् दोषरूपा क्वचित् गुणः। सुकुमारता दोषाभावः। कान्तिः दोषाभावः। एवं न 10 शब्दगुणाः स्वीक्रियन्ते ध्वनिवादिभिः अपितु एतेषु 3 गुणेषु एव ते 10 शब्दगुणाः अन्तर्भाविताः। इदानीम् अर्थगुणाः। तत्र अर्थगुणेषु प्रथमः यः ओजोगुणः विद्यते स ओजोगुणः वैचित्र्यमात्रमेव अस्ति। प्रसादः अधिकपदत्वदोषाभावमात्रं। माधुर्यम् अनभिकृतदोषाभावमात्रं। सौकुमार्यम् अमङ्गलरूपदोषाभावमात्रम्। उदारता अश्लीलतारूपदोषाभावमात्रम्। अर्थव्यक्तिः स्वभावोक्त्यलङ्कारे अन्तर्भावः। कान्तिः रसध्वनिगुणीभूतव्यङ्ग्ययोः अन्तर्भावः। श्लेषः विचित्रतामात्रं विद्यते। समता विषमतारूपदोषाभावमात्रं। समाधिः अर्थदर्शनमात्रम् अस्ति। इत्थं मम्मटाचार्येण वामनोक्तदशार्थगुणाः विश्लेषिताः समीक्षिताश्चेति। यथा च उक्तं तेन नार्थगुणावाच्याः प्रोक्ताः शब्दगुणाश्च ये वाच्याः वक्तव्याः इति। अर्थात् ये 10 अर्थगुणाः प्रतिपादिताः सन्ति वामनाचार्येण ते 10 अर्थगुणाः ध्वनिवादिभिराचार्यैः गुणत्वेन एव नाङ्गीकृताः अपितु दोषाभावत्वरूपेण एव तेषां 10 अर्थगुणानां निराकरणं ध्वनिवादिभिराचार्यैः प्रस्तुतम् इति। एवं मम्मटाचार्यो वामनोक्त 20 गुणान् विश्लेष्य कांश्चन गुणान् 3 एतेषु माधुर्योजः प्रसादेषु समाहृत्य कांश्चन दोषाभावमात्रं प्रतिपाद्य केषुचिच्च दोषान् प्रदर्श्य शब्दगुणान् 3 संख्यकान् साधितवान्
अथ च दश अर्थगुणान् सर्वथा निषेधितवान्। त्रिषु गुणेषु अंतर्भाव संदर्भे विश्वनाथाचार्यस्याभिमतम्। विश्वनाथेन पंडितराजगन्नाथेन चापि मम्मट प्रोक्त मार्गो अनुसृतः। वामनोक्ताः 20 गुणाश्च त्रिषु गुणेषु समाहृताः। यथा विश्वनाथेन प्रोक्तं प्राचीनाचार्य प्रोक्तेषु शब्दगुणेषु ओजः श्लेष समाधि उदारता प्रसादानामंतर्भावः ओजस्य एव जायते। समासरहित पदरचनया माधुर्य गुणाभिव्यक्ति हेतोः प्राचीनाचार्याणाम् अपृथकत्व रूपं माधुर्यं गृह्यते। सद्यो अर्थ प्रतीति बोधन रूपा अर्थ व्यक्ति प्रसाद रूपा गृह्यते। कांति सुकुमार गुणो ग्राम्यत्व दुह सर्वत्र दोष निराकरणेन दोष परिहार मात्रमेव। समता गुणः क्वचित् दोष एव, क्वचित् गुणत्वेन प्रतीयमानो अपि अन्येषु गुणेषु अंतर्भवति। चिरंतनैः आचार्यैः प्रोक्तेषु अर्थगुणेषु दशसु ओजः प्रसाद माधुर्य सुकुमारता उदारतासु दोषाभाव मात्रत्वमेव। अर्थव्यक्तिः स्वभावोक्तिरलंकारः। कांतिगुणो ध्वनि गुणीभूत व्यंग्योर अंतर्भवति। श्लेषो विचित्रता मात्रं समता च दोषाभाव मात्रं में भवति। समाधिरपि न गुणः अतो अर्थगुणाः वस्तुतो न गुणाः इति साहित्यदर्पणकारस्य मतम्। एवं नवीनाः ध्वनिवादिनः आचार्याः काव्ये केवलं 3 शब्दगुणान् माधुर्योजः प्रसादानेव स्वीकुर्वन्ति। अथ च ये वामनाचार्य प्रतिपादिताः 20 संख्याकाः 10 शब्दगुणाः 10 च अर्थगुणाः स्वीकृताः आसन्। तेषां 20 गुणानाम् अत्र निराकरणम् उपस्थापितम्। इदानीं विषय संग्रहः। इत्थं पाठेऽस्मिन् साहित्यशास्त्रे ध्वनिवादीनाम् आचार्याणां गुणनिरूपणं, वामनोक्त गुणानां 3 गुणेषु माधुर्य ओज प्रसाद गुणेषु एव कथम अंतर्भावः ध्वनिवादिभिः आचार्यैः कृतः। अपि च गुणानां रसैः सह कीदृशः सम्बन्धः, केन रसेन साकं कस्य गुणस्य सम्बन्धः, एतेषां त्रयाणां गुणानां किं स्वरूपम् अस्ति, यथा माधुर्यगुणस्य किं स्वरूपं किं लक्षणं, के च माधुर्यगुणस्य व्यञ्जकाः वर्णाः सन्ति, किं च माधुर्यगुणस्य उदाहरणं, तथैव ओजोगुणस्य किं स्वरूपं, के च व्यञ्जकवर्णाः भवन्ति ओजोगुणस्य, ओजोगुणस्य किम् उदाहरणं, पुनः प्रसादगुणस्य किं स्वरूपं किं लक्षणं, प्रसादगुणस्य व्यञ्जकाः वर्णाः के भवन्ति, प्रसादगुणस्य किम् उदाहरणम् अस्ति। एतत् सर्वं पाठेऽस्मिन् निरूपितम्। अनेन सह एव साहित्यशास्त्रे ये ध्वनिवादिनः आचार्याः सन्ति, यथा आनन्दवर्धनः, मम्मटः, विश्वनाथः, जगन्नाथश्च, एतेषाम् आचार्याणां काव्यगुणविषयकं किं चिन्तनमस्ति, एते आचार्याः काव्येषु गुणतत्त्वं कथं प्रतिपादयन्ति, कथं निरूपयन्ति, तदपि अत्र मया निरूपितम्। अनेन निरूपणेन अनेन विवेचनेन ध्वनिवादीनाम् आचार्याणां गुणनिरूपणं 3 गुणेषु एव कथं वामनप्रोक्तानां 20 गुणानाम् अंतर्भावः, तत्रापि 10 शब्दगुणानाम् अंतर्भावः 3 माधुर्योज प्रसादेषु एव जातः। पुनः ये 10 अर्थगुणाः वामनेन प्रतिपादिताः आसन्, तेषां 10 अर्थगुणानां निराकरणं कथं कृतं ध्वनिवादिभिराचार्यैः। तत्र के अर्थगुणाः दोषाभावत्व रूपाः सन्ति, के च अर्थगुणाः गुणाः एव न सन्ति, तदपि पाठेऽस्मिन् निरूपितम्। अनेन विवेचनेन साहित्यशास्त्रे ध्वनिवादी आचार्याणां यत् गुणविषयकं चिन्तनमस्ति, तत् चिन्तनं स्पष्टं भविष्यति इति। धन्यवादः। नमस्कारः।